ఓం శ్రీ గణేశాయ నమః. శ్రీమన్నారాయణీయం. చతుషష్టితమం దశకం. దశకం 64. గోవింద పట్టాభిషేక వర్ణనం. ఆలోక్య శైలోద్ధరణాది రూపం ప్రభావముచ్చైస్తవ గోపలోకాః విశ్వేశ్వరం త్వామభిమత్య విశ్వే నందం భవజ్జాతకమన్వపృచ్ఛన్ గర్గోదితో నిర్గదితో నిజాయ వర్గాయ తాతేన తవ ప్రభావః పూర్వాధికస్త్వయ్యనురాగయేషాం ఐధిష్ఠతావద్బహుమానभारः తతో వమానోదితతత్వబోధः సురాధిరాజः సహ దివ్యగవ్యా ఉपेत्य तृष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत् ऐरावतोपाहृतदिव्यगङ्गा पाथोऽपिरिन्द्रोऽपि च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमन्तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पितावदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरन्निमग्नाः खलु गोपसङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते करबदरवदेवं देवकुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः। सर्वत्र श्री गोविंद नाम संकीर्तनम्। गोविंद गोविंद।